हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। अरण्यकाण्डं पञ्चचत्वारिंशः सर्गः। आर्तस्वरं तु तं भर्तुर्विज्ञाय सदृशं वने, उवाच लक्ष्मणं सीता गच्छ जानीहि राघवम्, न हि मे हृदयं स्थाने जीवितं वावतिष्ठति, क्रोशतः परमार्तस्य श्रुतः शब्दो मया भृशम्, आक्रन्दमानं तु वने भ्रातरं त्रातुमर्हसि, तं क्षिप्रमभिधावत्वं भ्रातरं शरणैषिणं, रक्षसां वशमापन्नं सिंहानामिव गोवृषम्, न जगाम तथोक्तस्तु भ्रातुराज्ञाय शासनं, तमुवाच ततस्तत्र कुपिता जनकात्मजा, सौमित्रे मित्ररूपेण भ्रातुस्त्वमसि शत्रुवत्, यस्त्वमस्यामवस्थायां भ्रातरं नाभिवत्स्यसे, इच्छसि त्वं विनश्यन्तं रामं लक्ष्मणमत्कृते, लोभात् त्वं मत्कृते नूनं नानुगच्छसि राघवं, व्यसनं ते प्रियं मन्ये स्नेहो भ्रातरि नास्ति ते, तेन तिष्ठसि विश्रब्धं तमपश्यन् महाद्युतिं, किं हि संशयमापन्ने तस्मिन्निह मया भवेत्, कर्तव्यमिह तिष्ठन्त्या यत्प्रधानस्त्वमागतः, इति ब्रुवाणां वैदेहीं बाष्पशोकपरिप्लुताम्, अब्रवील्लक्ष्मणस्त्रस्तां सीतां मृगवधूमिव, पन्नगासुरगन्धर्वदेवमानुषराक्षसैः, अशक्यस्तव वैदेही भर्ता जेतुं न संशयः, देवि देवमनुष्येषु गन्धर्वेषु पतत्रिषु, राक्षसेषु पिशाचेषु किन्नरेषु मृगेषु च दानवेषु च घोरेषु स न विद्येत शोभने, यो रामं प्रतियुध्येत समरे वासवोपमम्, अवध्यः समरे रामो नैवं त्वं वक्तुमर्हसि, न त्वामस्मिन् वने हातुम् उत्सहे राघवं विना, अनिवार्यं बलं तस्य बलैर्बलवतामपि, त्रिभिर्लोकैः समुद्युक्तैः सेश्वरैरपि सामरैः, हृदयं निर्वृतं तेस्तु सन्तापस्त्यज्यतामयम्, आगमिष्यति ते भर्ता शीघ्रं हत्वा मृगोत्तमं, न च तस्य स्वरो व्यक्तं मायया केन चित्कृतः, गन्धर्वनगरप्रख्या माया सा तस्य रक्षसः, न्यासभूतासि वैदेही न्यस्ता मयि महात्मना, रामेण त्वं वरारोहे न त्वां त्यक्तुमिहोत्सहे, कृतवैराश्च वैदेही वयमेतैर्निशाचरैः, खरस्य निधनादेव जनस्थानवधं प्रति, राक्षसा विविधा वाचो विसृजन्ति महावने, हिंसा विहारा वैदेही न चिन्तयितुमर्हसि, लक्ष्मणेनैर्वमुक्ता सा क्रुद्धा संरक्तलोचना, अब्रवीत् परुषं वाक्यं लक्ष्मणं सत्यवादिनम्, अनार्याकरणारम्भ नृशंसकुलपांसन, अहं तव प्रियं मन्ये रामस्य व्यसनं महत्, रामस्य व्यसनं दृष्ट्वा तेनैतानि प्रभाषसे, नैतच्चित्रं सपत्नेषु पापं लक्ष्मण यद्भवेत्, त्वद्विधेषु नृशंसेषु नित्यं प्रच्छन्नचारिषु, सुदुष्टस्त्वं वने रामम् एकमेकोऽनुगच्छसि, मम हेतोः प्रतिच्छन्नः प्रयुक्तो भरतेन वा, तन्न सिद्ध्यति सौमित्रे तव वा भरतस्य वा, कथमिन्नी वरश्यामं पद्मपत्रनिभेक्षणम्, उपसंश्रित्य भर्तारं कामयेयं पृथग्जनम्, राम समक्षं तव सौमित्रे प्राणांस्त्यक्षे न संशयः,
रामं विना क्षणमपि न हि जीवामि भूतले इत्युषः परुषं वाक्यं सीतया रोमहर्षणम् अब्रवीद् लक्ष्मणः सीतां प्राञ्जलिर्विजितेन्द्रियः उत्तरं नोत्सहे वक्तुं दैवतं भवति मम वाक्यमप्रतिरूपं तु न चित्रं स्त्रीषु मैथिली स्वभावस्त्वेष नारीणामेवं लोकेषु दृश्यते विमुक्तधर्माश्च पलास्तीक्ष्णाभेतकरा स्त्रियः न सहे कीदृशं वाक्यं वैदेही जनकात्मजे श्रोत्रयोरुभयोर्मेद्य तप्तनाराचनः सन्निभम् उपशृण्वन्तु मे सर्वे साक्षिभूता वनेचराः न्यायवादी यथा न्यायम् उक्तोऽहं परुषं त्वया धिक्त्वामद्य प्रणश्यत्वं यन्मामेवं विशङ्कसे स्त्रीत्वलदुष्टं स्वभावेन गुरुवाक्ये व्यवस्थितम् गमिष्ये यत्र काकुत्स्थः स्वस्ति तेस्तु वरानने रक्षन्तु त्वां विशालाक्षि समग्रावनदेवताः निमित्तानि च घोराणि यानि प्रादुर्भवन्ति मे अपि त्वां सह रामेण पश्येयं पुनरागतः न वेत्त्येतन्न जानामि वैदेही जनकात्मजे लक्ष्मणेनैव मुक्ता सा रुदन्ती जनकात्मजा प्रत्युवाच ततो वाक्यं तीव्रं बाष्पपरिप्लुता गोदावरीं प्रवेक्ष्यामि विना रामेण लक्ष्मण अबन्धिष्येऽथवा त्यक्ष्ये विषमे देहमात्मनः पिबाम्यहं विषं तीक्ष्णं प्रवेक्ष्यामि हुताशनं न त्वहं राघवादन्यं पदापि पुरुषं स्पृशे इति लक्ष्मणमाकृष्य सीता दुःखसमन्विता पाणिभ्यां रुदती दुःखादुदरं प्रजघानः तामार्तरूपां विमना रुदन्तीं सौमित्रिरालोक्य विशालनेत्राम् आश्वासयामास न चैव भर्तुस्तं भ्रातरं किञ्चिदुवाच सीता ततस्तु सीतामभिवाद्य लक्ष्मणः कृताञ्जलिः किञ्चिदभिप्रणम्य च अन्वीक्षमाणो बहुशश्च मैथिलीं जगाम रामस्य समीपमात्मवान् इत्यर्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये आरण्यकाण्डे 45 सर्गः। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे।